द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्च चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादथाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिकिवाहनः एतत् षोडशनामानि जपेत् सम्यक् स दादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विश्यानार्थी फलं लभेत् कन्यार्थी लभते कन्या जयम् पुत्रार्ति पुत्रलाभश्च धनार्थी लभते धनः आयुरारोग्यवश्यश्च धनधान्यसुखावहम् इति श्री सुब्रह्मण्य षोडशनामस्तोत्र सम्पूर्णम्